ऐश्वर्याभिवृद्ध्यर्थं सूर्यादीनां नवानां ग्रहाणां अत्यन्त अनुकूल्यता फलस्थित्यर्थं लक्ष्मी गणपति पूजां करिष्ये नमो व्रातपतये नमो गणपतये नमः नमस्ते अस्तुतंसराय सर्वगणाय परिवार समेत गणपति गणपयामि पूजयामि पूर्णिते राजावरणो द्रवन्ते राजावरणो द्रवन्देहो बृहस्पतिः द्रवन्त इन्द्रश्चाग्निश्च राष्ट्रन्धारयतां ध्रुवम् अयं मुहूर्तः सुमुहूर्तो अस्तु शुभमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त अनुकूल्यता फलसिद्धिरस्तु करोतु वर्णो राजदेवो गुरुद्रवम् राष्ट्रवर्धेतां तच्छ्यो नामृणीमहे दातुं यज्ञाय दातुं यज्ञपते दैवीके स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातवेशजं षण्णोऽस्तुत्यपदे षण्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विस्मतो रत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च पद्यं कृतामृतस्येषानः हिरण्येनातिरोहति एतावानस्य महिमा ध्रुवं करोतु वरुणो राजदेवो करोद्रुवो राष्ट्रवर्धयतां ध्रुवम् धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तुते वैनतेय सोमं पिबतु रुद्रः ध्रुवन्ते राजा वरुणो ध्रुवन्देहो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् अयं मुहूर्तः सुमुहूर्तो अस्तु शुभमुहूर्तकाले सूर्याधीनां नवानां ग्रहाणाम् अत्यन्त अनुकूल्यता फलसिद्धिरस्तु।